प्रथयामहे ततो नो अभयम् कृधे भगवन् सद्भितपतन्न कूतये विद्विषो विमृधो जहि स्वस्तिदा विषत्पतिर्वृत्रः विमृधो वशे वृषेन्द्रः पुर एतु न स्वस्तिदा अभयङ्करः स्वस्ति न इन्द्र वृद्धश्रवा स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमि स्वस्ति नो बृहस्पतिर्दधातु आपान्तमन्युस्त्रफलप्रभर्माधुनिश्रिमेवाञ्छलमागुम् मृजीषे सोमो विश्वान्यतसापनाभिनार्वागिन्द्रम् प्रतिमानानि देभुः ब्रह्मज्ञानम् प्रथमम् पुरस्तात्रे मदस्तुरजावेन आवह स बुद्ध्या उपमा अस्य विष्ठात् ततश्चयो निमदश्च विवः यो न पृथिविभवान् ऋक्षराणि देशनि यच्छानश्चर्म सप्रथाः ब्रह्मद्वारान्दुराधनिकान् नित्यपुष्टान् करीषिणीम् ईश्वरेतुम् सर्वभूतानाम् तामिह बह्वये श्रियम् श्रीर्मे भजतो अलक्ष्मीर्मे नश्यतो विश्वमुखा वै देवाश्छन्दोभिरिमा लोकाननपजय्यमभ्यजयन् महागम् इन्द्रो वज्रबाहुष्टोडये धर्म यच्छतु स्वस्ति नो मघवाकरोतु हन्तु पाप्तानय्योऽस्मान् वेष्टे सोमानज्ञस्करणम् कृणहि ब्रह्मणस्पदे तच्छेवन्तय्य औषिधम् शरीरयज्ञमलम् कुलेदम् तस्मिन् सेदतुजोऽस्मान् वेष्टे शरणम् पवित्रम् विददम् पुराणैयेन भूतः सरति दुष्कृतानि तेन पवित्रेण शुद्धेन भूता अतिपाप्मानवरादिन्तरेम सजोषा इन्द्रसकलो मरुद्भिः सोमम् विववृत्रहम् घोरविद्वान् जहि शत्रूगुम् प्रपमृदोऽनुदत्पाथाभयम् कृणुहि विश्वतो नः सुमित्राण आपरोषधयः सन्तु दुर्मित्रास्तस्मै भूयाधुर्योऽस्मान् वेष्टियम् च भयम् विष्मः आपोहिष्ठामजोऽभुभक्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः विशतेरिव मातरः तस्मा अरङ्गमामभोजस्य क्षयाय जन्मधा आपोधन यथा जनः